अपि तरुणा तपं करुणया हरन्ति नृणाम् अभङ्गुरुतनुत्विषां बलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। अयं मंगलाचरणश्लोकः वर्तते। रसगंगाधरे इदं पद्यं मंगलाचरणम् अस्ति। अस्य पद्यस्य विषये पूर्वं प्रतिपादितम्। इतः अग्रेपि कानिचन पदानि सन्ति, तेषाम् अभिप्रायः प्रकाश्यते। तत्र श्रीमद्ज्ञानेन्द्रभिक्षोः इति द्वितीयं पद्यं वर्तते। पाषाणादपि पीयूषम् इति तृतीयं पद्यम् अस्ति। अस्मिन् पद्ये एतस्मिन् पद्यद्वये ग्रंथकारः सूचयति यत् मयि या विद्या वर्तते सा संप्रदायात् प्राप्ता। गुरु शिष्य परंपरया मया विद्या अधिगता। तो स्वविद्यायाः सांप्रदायिकत्वं सूचयितुं पद्यद्वयं लिख्यते। संप्रदाय प्राप्ता या विद्या भवति सा केनचित् कल्पिता न भवति। तादृशीं विद्याम् अधिगत्य मया पंडितराजेन एष रसगंगाधर नामकः ग्रंथः रचितः। अतः एतस्मिन् ग्रंथे प्रतिपाद्याः ये सन्ति विषयाः ते मयैव कल्पिताः न सन्ति। रसगंगाधर प्रतिपाद्य विषयेषु स्वकल्पितत्वस्य निरासाय एवं स्वविद्यायाः संप्रदाय सिद्धतायाः प्रतिपादनार्थं पद्यद्वयं वर्तते। पद्यद्वये रसगंगाधरकारस्य मातुः पितुः च नाम लभ्यते। तत्र द्वितीयं पद्यं वर्तते श्रीमद्ज्ञानेन्द्रभिक्षोरधिगत सकल ब्रह्म विद्या प्रपंचः काणादि राक्षपादीरपि गहन गिरो यो महेन्द्रादवेदीत् देवादेवाध्यगिष्ट स्मरहर नगरे शासनं जैमिनीयं शेषांक प्राप्त
शेषा मलभणितिरभूत सर्वविद्याधरो यः। अत्र यदिति सर्वनाम्ना रसगंगाधरकारस्य पितुः पेरुभट्टस्य परामर्शः वर्तते। पेरुभट्टः तस्य महागुरुः वर्तते। तो पेरुभट्ट नामकस्य महागुरोः परामर्शः यत् शब्देन वर्तते। तो यह पेरुभट्ट नामकः मामकीनः महागुरुः आसीत्। सः इति पदेन अग्रिमेन पद्येन संबंधः अस्ति। तो यह पेरुभट्ट नामकः महागुरुः अवेदीत ज्ञातवान्। विद्ज्ञाने इति धातोः लुङि प्रथम पुरुषस्य एकवचनं वर्तते। तो यह पेरुभट्टः ज्ञातवान्। कीदृशः यः तर्हि उच्यते अधिगत सकल ब्रह्म विद्या प्रपंचः। अधिगतः प्राप्तः सकलः ब्रह्म विद्यायाः वेदांत विद्यायाः प्रपंचः विस्तारः येन सः यः वर्तते पेरुभट्टः। तस्मात् वेदांत विद्या प्रपंचः अधिगतः प्राप्तः तो उच्यते श्रीमज्ज्ञानेन्द्र भिक्षोः। श्रीमान् चासौ ज्ञानेन्द्र भिक्षुः यः आसीत्। तस्मात् मदीयेन गुरुणा महागुरुणा पेरुभट्टेन वेदांत विद्या समग्रा अधिगता प्राप्ता। ज्ञानेन्द्र भिक्षुः श्रीमान् वर्तते। श्री शब्देन अत्र सरस्वती विवक्षिता एवं च ब्रह्मवर्चसं ब्रह्म तेजः अपि विवक्षितम्। वेदाध्ययनादिजन्यं तेजः ब्रह्मवर्चसं भवति। एवं सरस्वती मान् ब्रह्मवर्चस्वी इति श्रीमच्छब्दस्य अर्थः वर्तते। यः ब्रह्मवर्चस्वी आसीत्, यः विद्यावान् आसीत्, सरस्वतीमान् आसीत्, सरस्वत्याः यस्मिन् प्रसादः आसीत्, स श्रीमान् यः वर्तते ज्ञानेन्द्र भिक्षुः। तस्मात् वेदांत विद्यां पेरुभट्टः अधिगतवान्। श्रीमज्ज्ञानेन्द्र भिक्षो यधिगतः
सकलः संपूर्णः ब्रह्मविद्यायाः वेदविद्यायाः प्रपञ्चः विस्तारः येन सहजः वर्तते पेरुभट्टः यः अवेदीत ज्ञातवान् किं ज्ञातवान् तद्गहनगिरः गहनाः च इमाः गिरः गहनगिरः गंभीराः उक्तयः ताः गहनगिरः गंभीराः उक्तिः द्वितीयायाः बहुवचनं वर्तते तो गहनगिरः गंभीराः उक्तिः ज्ञातवान् कीदृशीः गहनगिरः तत्काणादीः आक्षपादीः अपि कणादेन प्रोक्ताः गहनगिरः गंभीर वाक्यरूपाः गंभीरार्थबोधकाः निगूढ़ार्थबोधकाः ये शब्दाः सन्ति तो गहन कणादेन प्रोक्ताः गहनगिरः वैशेषिक शास्त्रम् तक्काणादिः गहनगिरः अवेदीत कणादेन प्रोक्ताः गहनगिरः वैशेषिक शास्त्रम् ज्ञातवान् पुनः काणादि आक्षपादीः अक्षपादः गौतमः उच्यते तस्य पादे चरणे अक्षी आसीत् इति जनश्रुतिः वर्तते अतः अक्षपादः यः वर्तते गौतमः तत् अक्षपादेन प्रोक्ताः गहनगिरः तन्न्यायशास्त्राणि अक्षपादेन प्रोक्तानि यानि वाक्यानि सन्ति यानि गहनानि सन्ति यानि न्यायशास्त्र शब्देन उच्यन्ते तानि ताः गहनगिरः यः महेन्द्रात् अवेदीत महेन्द्र नामकात् विदुषः स गहनाः गिरः वैशेषिक शास्त्राणि न्यायशास्त्राणि च यः ज्ञातवान् पुनः उच्यते यह अध्यगिष्ट अधीतवान् इंग अध्ययने धातुः वर्तते स नित्यम् अधिपूर्वः भवति तस्य अधिपूर्वकस्य इङः लुंग लकारे प्रथम पुरुषे एक वचने रूपम भवति अध्यगिष्ट अस्य अर्थः वर्तते अधीतवान् यः अधीतवान् पठितवान् किं पठितवान् शासनं पठितवान्
शासनम शास्त्रम यह पठितवान शिष्यते अनेन इति शासनम शास्त्रम पठितवान। किम शास्त्रम तो जैमिनीयम, जैमिनिना प्रोक्तम यत् शास्त्रम वर्तते तत् जैमिनीयम शासनम मीमांसा शास्त्रम यह अधीतवान। कस्मात् तद्देवात् एव नामैक देशग्रहणेन नामग्रहणं भवति। अतः देव शब्देन अत्र खण्डदेवोपाध्यायः खण्डदेवः गृह्यते। तो देवात् एव इति कथनस्य तात्पर्यं वर्तते कि देवस्वरूपादेव खण्डदेवात्। स्मरहर नगरे स्मरहरः शिवः तस्य नगरे पुरे काश्यां जैमिनीयं शासनम् अधीतवान्। एवं यह शेषांक प्राप्त शेषा मलभणिति ही अभूत। अभूत इति क्रियापदम वर्तते। यह इति पदम कर्तारं निर्दिशति, कर्तृपदम वर्तते। तो यह कीदृशः अभूत? तो शेषांक प्राप्त शेषामल भणिति। शेषः वर्तते अंकः उपनाम यस्य नामैक देशो वा यस्य स शेषांकः शेषवीरेश्वर नामकः। यह महावैयाकरणः तस्मात् शेषांकात् प्राप्ता अधिगता शेषस्य शेषनागस्य पतंजलेः अमलाः विशुद्धाः भणितयः भाष्यरूपाः येन सह पेरुभट्टः शेषवीरेश्वरात् महाभाष्यम् अधीतवान्। व्याकरण शास्त्रं प्राप्तवान्, व्याकरण ज्ञानं प्राप्तवान्। एवं अनेन पद्येन बोध्यते यत् पंडितराजस्य पिता पेरुभट्टः वेदांत विद्यायां वैशेषिक शास्त्रे न्याय शास्त्रे एवं व्याकरण शास्त्रे च नदीष्णः आसीत्। अयं वेदांत वैशेषिक न्याय मीमांसा व्याकरण शास्त्राणि विद्वान् आसीत्। तत्र वेदान्तस्य गुरुः ज्ञानेन्द्र भिक्षुः
न्याय वैशेषिकयोः गुरुः महेन्द्रः, मीमांसा शास्त्रस्य गुरुः खण्डदेवः, व्याकरण शास्त्रस्य गुरुः शेषवीरेश्वरः। एवं एतानि शास्त्राणि यः जानाति तस्य सर्वशास्त्रेषु गति भवति, सर्वशास्त्राणि स वेत्ति। अतः स पेरुभट्टाख्यः महागुरुः सर्वविद्याधरः अभूत्। सर्वासां विद्यानां चतुर्दशानां अष्टादशानां वा शास्त्रे वर्णितानां विद्यानां धरः ज्ञाता सर्वविद्याविज्ञः अभूत् इति अस्य द्वितीयपद्यस्य अर्थः वर्तते। अस्मिन् श्लोके वेदांत शास्त्रस्य ज्ञान प्रसंगे अधिगत शब्दस्य प्रयोगः कृतः। अधिगत शब्दस्य प्रयोगेन अत्र द्योत्यते यत् वेदांत शास्त्रं तस्य हृदयगतम् अभूत्, हृदयंगमं जातं, हृदये प्रविष्टम्। हृदये वेदांत शास्त्रं प्राप्तम्। न्यायादीनि यानि शास्त्राणि सन्ति तेषां फलं ज्ञानमेव भवति। अतः अवेदीति इति पदं प्रयुक्तं। ज्ञानार्थकः विद धातुः प्रयुक्तः। मीमांसा या वर्तते सा वेद संबद्धा वर्तते। वेदस्य अध्ययनं भवति गुरुपूर्वकं, गुरुमुखपूर्वकं। स्वाध्यायोऽध्येतव्यः इति ही विधिः वर्तते। तो मीमांसायाः वेद संबद्धत्वेन अध्यगिष्ट इति अत्र अध्ययनार्थकः अधिपूर्वकः ईंग धातुः प्रयुक्तः। व्याकरण शास्त्रं शब्दस्य शुद्धेः कारणं भवति। शब्द शुद्धता ज्ञानस्य कारणम् अस्ति। अतः व्याकरण शास्त्रं स्वयमेव शुद्धं भवति, अमलं भवति। तो अमल भणितिः इत्यत्र भणितौ अमलत्व विशेषणेन सूचितं यत् येन शास्त्रेण अमलाः विशुद्धाः शब्दाः ज्ञाप्यन्ते तत्शास्त्रं वस्तुतः स्वयं अमलं भवति। एवं अधिगत
अवेदित अध्यगिष्ट अमल इति शब्द प्रयोगस्य स्वारस्यं रसचंद्रिकायां प्रकाशितम्। तो एतादृशः यः आसीत् अग्रिमे पद्ये वदति पाषाणादपि पीयूषं स्यन्दते यस्य लीलया तं वन्दे पेरुभट्टाख्यं लक्ष्मीकान्तं महागुरुम्। इतः पूर्वस्मिन् श्लोके सर्वविद्याज्ञानं पेरुभट्टे प्रकाशितम्। अग्रिमेन पद्येन तस्य कुशलाध्यापकत्वं प्रकाश्यते। सर्वशास्त्राभिज्ञोऽपि जनः स्वविद्या संक्रान्तौ सफलः कदाचित् न भवति। यस्मिन् विद्या वर्तते विद्या संक्रांति कौशलं च वर्तते स एव वस्तुतः विद्वान् अध्यापकः सम्माननीयश्च इति यस्योभयम् इत्यादिना कालिदासेनापि सूचितम्। त अग्रिमे पद्ये उच्यते कि पाषाणात् अपि यः पाषाणकल्पः अत्यंत जड़ः वर्तते शिष्यः तस्मादपि यस्य पेरुभट्टस्य लीलया चेष्टाविशेषेण क्रीडामात्रेण वा ज्ञानामृतं स्यन्दते प्रवहति। स्यन्दु प्रस्रवणे इति धातुः वर्तते। पेरुभट्टस्य लीला मात्रेण तन्निष्ठायाः विद्यायाः संक्रांतिः शिष्ये भवति स्म। एवं अध्यापन कौशलं तत्र आसीत्। लीलापदेन यथा क्रीडायाम् आनन्दः भवति तथैव सूचितम् अध्यापने शिष्याः ततः विद्याधिग्रहणे आनन्दम् अनुभवन्ति स्म। आनन्दपूर्वकं विद्याः गृह्णन्ति स्म। अतएव मर्म प्रकाशे लिख्यते यत् पंडितराजः यत्र वदति आत्मानम् उद्दिश्य यद्यपि अन्य विषयेपि वक्तुं शक्यते किन्तु कथयति पाषाणकल्पः जडः यः अहं पंडितराजः तस्मात् पीयूषं ज्ञानामृतं यस्य लीलया चेष्टामात्रेण क्रीडामात्रेण स्यन्दते
प्रवहति। मर्म प्रकाशस्य पंक्तिः वर्तते, तेन तन्मुखश्रवण मात्रेण पाषाणतुल्यस्य स्वस्य सकल विद्याविर्भावः अनायासेन सूचितः। अनायासेन सकलाः विद्याः जड़ेनापि मया स्वमहागुरोः पेरुभट्टात् अधिगताः। अन्ये व्याख्यातारः वदन्ति यत् पाषाणादपि पीयूषम् इत्यनेन तस्य पेरुभट्टस्य कवित्वं सूच्यते। तादृशं कवित्वं तस्मिन् पेरुभट्टे आसीत्, येन तत्कविता श्रवणेन जडादपि रसप्रवाहः भवति स्म। जडः अपि पाषाणकल्पः यः वर्तते सोऽपि रसम् अनुभवति स्म। तादृक् काव्यस्य कर्ता अयम् आसीत्। एवं पूर्वश्लोकेन सूचितं यत् मदीय विद्या संप्रदायाधिगता वर्तते, संप्रदायात् प्राप्ता वर्तते, एवं कवित्वम् अपि संप्रदायात् एव प्राप्तं वर्तते। न तु मयि पंडितराजे कवित्वं नूतनतया उद्भूतं प्रादुर्भूतम्। पाषाणतुल्यात् नीरसादपि जनात् यस्य लीलया यस्य काव्यरूपया क्रीडया पीयूषं रसामृतं रसः स्यन्दितः भवति, स्यन्दते। एवं कवित्वं सर्वशास्त्राभिज्ञत्वं च पेरुभट्टे प्रतिपादितम्। सर्वशास्त्रज्ञान सत्वेपि कवित्वाभावे पूर्णता न भवति। सकलस्य वैदुष्यस्य परिणतिः कवित्वे भवति, काव्ये एव भवति। अतएव भामहस्य वचनं स्मर्तुं शक्यते, यः कथयति गुरूपदेशादध्येतुं शास्त्रं जडधियोप्यलम्। गुरोः यदि कौशलं वर्तते तर्हि शास्त्राणि अध्येतुं शक्यन्ते। जडधिभिः अपि जडैः अपि अध्येतुं शक्यन्ते, ज्ञातुं शक्यन्ते। किन्तु काव्यं तु जायते जातु कस्यचित् प्रतिभावतः। अतः सर्वविद्यायाः फलं प्रतिभोत्पत्तिः या सर्वविद्या लाभः सर्वज्ञानम् एव व्युत्पत्तिः वर्तते। तज्जन्या प्रतिभा ततश्च काव्यम्। अतः रसगंगाधरकारः वदति, मामकीने महागुरौ पेरुभट्टे
शास्त्रम कवित्वं च उभयम आसीत्। शास्त्र ज्ञानम कवित्वं च आसीत्। एवं यस्य लीलया यह इत्यादिना यच्छब्देन निर्दिष्टः यह स तं वन्दे इत्यत्र तच्छब्देन परामृश्यते। तत्तम् अहं वन्दे वदी अभिवादनस्तुत्योः तत्तं वन्दे तम् अभिवादये। तम कम तमहागुरुम। गुरौ महत्वम अत्र विशेषणं दत्तम। गुरुस्तु महानेव भवति तत्रापि महत्वं दत्तम कि महागुरुः स आसीत् इत्यनेन सूच्यते। जन्मदातृत्वेन स गुरुः अस्त्येव एवं विद्यादातृत्वेनापि स गुरुः वर्तते। एकस्मादेव स्वपितृरूपात् गुरोः मया सकलाः विद्याः कवित्वं च अधिगतम्। मत् पितृनिष्ठा विद्याः कवित्वं च मयि संक्रांतम् इति महत् शब्देन पेरुभट्टस्य जन्मदातृत्वं विद्यादातृत्वं च सूच्यते। तो महागुरुं वंदे कीदृशं त पेरुभट्टाख्यम्। पेरुभट्टः यस्य आख्या वर्तते नाम वर्तते तम। पुनः कीदृशं त लक्ष्मीकान्तम्। लक्ष्मीकान्तः विष्णुः वर्तते तर्हि विष्णुस्वरूपं लक्ष्मीकान्ताभिन्नं पेरुभट्टाख्यं महागुरुम्। गुरुर्ब्रह्मा गुरुर्विष्णुः इति विष्णोः गुरुरूपता प्रतिपादिता अस्ति। तो विष्णुस्वरूपिणं पेरुभट्टाख्यं महागुरुं वंदे। लक्ष्मी शब्दे तत्र श्लेषः वर्तते। तेन लक्ष्मी नाम्नी माता पंडितराज जगन्नाथस्य अस्ति। तो लक्ष्म्याः कांतं तो लक्ष्मी या वर्तते पत्नी सा एव अस्ति लक्ष्मी। तो लक्ष्म्य भिन्ना लक्ष्मी स्वरूपा या वर्तते लक्ष्मी एतन्नाम्नी महिला तस्याः पतिम्। अर्थात मम मातु नाम लक्ष्मी वर्तते इति व्यंजनया प्रकाश्यते। अभिधया तथा प्रकाशने अनौचित्यं किंचित या भाति। सदाचारः प्रायेण नास्ति यत् कश्चित् स्वपितरं न वदति अमुक्याः पतिं त्वां पितरं वंदे। अतः विष्णुस्वरूपत्वेन
विष्णुस्वरूपं त्वामहं वन्दे इति अर्थः यदा पर्यवसन्नः भवति तदा प्रकरणवशेन लक्ष्मीः तस्य माता वर्तते इत्यपि अर्थः प्रतीयते। एवं विधा आशयः रसचंद्रिकायां प्रकाशितः वर्तते। एवं यस्मिन् मयि पंडितराजे विद्या संप्रदाय सिद्धा कवित्वं च संप्रदाय सिद्धम तेन पंडितराजेन रचिते रसगंगाधरे अप्रामाण्यस्य अवसरः नास्ति। अतः एतन्न चिन्तनीयं यत् रसगंगाधरे यावन्तः विचाराः सन्ति ते स्वकल्पिताः सन्ति, निराधाराः सन्ति इति न मन्तव्यम्। विचारितानां विषयाणां मूलं वर्तते। एतत् पद्यद्वयेन अत्र प्रतिपादितम्। अग्रिमं पद्यं वर्तते अग्रिम पद्येन सूच्यते कि रसगंगाधरः यः वर्तते सो पूर्वः ग्रन्थः नवीनः ग्रन्थः वर्तते। समूलः ग्रन्थः वर्तते इति तु समूलत्वम् उक्तम्, तत्रापि अपूर्वत्वम् अपि यत्र अस्ति इति प्रतिपादनाय अग्रिमं पद्यम् उच्यते। निमग्नेन क्लेशैः मननजलधेरन्तरुदरं मयोन्नीतो लोके ललितरसगंगाधरमणिः हरन्नन्तर्ध्वान्तं हृदयमधिरूढो गुणवताम् अलङ्कारान् सर्वान् गलितगर्वान् रचयतु। रचयतु इति क्रियापदं वर्तते। लोट्लकारस्य रच धातुः अस्ति। रचयतु अस्य अभिप्रायः करोतु। जनयतु, रचयतु, कः रचयतु तर्हि कर्तृपदं वर्तते ललितरसगंगाधरमणिः। रसगंगाधरः एव रसगंगाधर नामकः ग्रंथः एव अर्थ प्रकाशकत्वेन मणिः वर्तते। मणिः यथा स्वभाषा अर्थान् प्रकाशयति तथा रसगंगाधरः अपि अलंकार शास्त्रीयान् अर्थान् प्रकाशयति। एवं अर्थ प्रकाशकत्वेन रसगंगाधरस्य मणिना सादृश्यं वर्तते। अतः रसगंगाधरे मणित्वम् आरोपितम्। रसगंगाधरः एव मणिः इति मयूरव्यंजकादिः समासः। यत्र मयूरव्यंजकादित्वेन समासः भवति रूपकालंकारः तत्र स्वीक्रियते। तत्रापि
ललित इति विशेषणं दत्तं वर्तते कि ललितः रमणीयः रसगंगाधरमणिः एषः वर्तते। अत्र विषय प्रतिपादनस्य लालित्यम् अस्ति। रसगंगाधरे हि यत् किंचिदपि उच्यते तत्र संदेहः न भवति। विषय प्रतिपादने स्पष्टता लभ्यते एवं प्रसाद गुण संपन्नता इति वक्तुं शक्यते। अर्थबोधकत्वं शब्देषु अस्ति। यथा काव्य प्रकाशादौ एकस्य वाक्यस्य अनेके अर्था भवन्ति प्रायेण तत्र व्याख्यान भेदाः भवन्ति, तथा अत्र संभावना नास्ति। अतः स्फुटार्थ अर्थ प्रतिपादने स्पष्टता रसगंगाधरस्य लालित्यं वर्तते। रसः एव गंगा तस्याः धरः प्रतिपादकः रसगंगाधरः, अथवा गंगाधरः शिवः। तो रसः यह वर्तते स एव गंगाधरः। भगवान शिवः गंगाधरः चिद्रूपः। अतः भग्नावरणा चिदेव रसः इति अग्रे वक्ष्यति रस निरूपण प्रकरणे। तर्हि रसः एव गंगाधरः, रसगंगाधरः, अथवा रसः यः वर्तते स गंगा वर्तते। तस्याः रसरूपायाः गंगायाः अयं धरः अस्ति, धारकः अस्ति, प्रतिपादकः अस्ति। गंगा सदृशः यः पवित्रः रसः तस्य प्रतिपादकः अयं ग्रन्थः। रसरूपायाः गंगायाः धरत्वं नाम प्रतिपादकत्वं। रसगंगां धरति इति विग्रहः न कर्तव्यः, यतो हि ततः कर्मणि अण प्रवर्तेत, तदा रसगंगा धारः इति शब्दः स्यात्, न तु धरः। अतः धरति इति धरः इति पचाद्यच स्वीकरणीयः। तदनन्तरं षष्ठी तत्पुरुषः। तो ललित रसगंगाधर मणिः यः वर्तते स रचयतु। अयं ललित रसगंगाधर मणिः कीदृशः अस्ति? उन्नीतः अस्ति। ऊर्ध्वं नीतः अस्ति, प्रापितः अस्ति, उद्धृतः अस्ति। उद्धृतः वर्तते। कस्मात् उद्धृतः वर्तते? तर्हि मनन जलधेः मनन रूपः यह वर्तते जलधिः मर्म प्रकाशः लिखति युक्ति हेतुकानो चिंतन रूपो दध्युधर मध्ये। रस मर्म प्रकाशस्य एतेन वचनेन प्रतीयते यत् मनन जलधेः इति पदस्य संबंधः अंतरुदरम इति पदेन अस्ति। किंतु
एतादृशमपि व्याख्यानं लभ्यते मनन जलधेः अयम् उन्नीतः। उन्नयन क्रियां प्रति मनन रूपस्य चिंतन रूपस्य जलधेः अपादानत्वं यथा समुद्रात् कौस्तुभमणिः उद्धृतः। तो उभयथा व्याख्यानं कर्तुं शक्यते। तो पूर्वं मया क्रियते मनन जलधेः युक्त्या यत् गभीरं चिन्तनं, तो चिन्तनं यत् गभीरं वर्तते तत् गांभीर्येण दुरवगाहत्वेन जलधिः अस्ति, तस्मात् उन्नीतः। कौस्तुभमणिः अपि जलधेः एव उन्नीतः वर्तते। तो उन्नीतः केन उन्नीतः? तो मया। मया इत्यत्र अर्थांतर संक्रमित वाच्य ध्वनिः अस्ति। मया इति पदस्य केवलः पंडितराजः जगन्नाथ इति नार्थः, अपितु संप्रदाय प्राप्त विद्या कवित्व विशिष्टः। अनेन मननस्य शास्त्रानुकूलत्वं द्योत्यते। मंतव्यः श्रुतिवाक्यतः मननं भवति शास्त्रानुसारी, न तु स्वच्छंदं किमपि मननं चिंतनं मननम् इति वक्तुं न शक्यते। अतएव आत्मावारे श्रोतव्यो मंतव्यो निदिध्यासितव्यः। तो मननं तत्र शास्त्रानुकूल तर्कैः स्वीक्रियते। तो मया संप्रदाय प्राप्त विद्या कवित्वेन जगन्नाथेन अयम् उन्नीतः अस्ति, न तु साधारणेन येन केनापि विदुषा। कीदृशेन मया? तो निमग्नेन प्रविष्टेन येन प्रवेशः कृतः। कुत्र? त अंतरुदरम्। उदरस्य अन्तः, उदर शब्देन मध्यभागः लभ्यते। तो मध्यस्यापि मध्ये, मने सूक्ष्मादपि सूक्ष्मे स्थले विषये निमग्नेन अंतरुदरम्। तो कस्य अंतरुदरम्? तो सन्निधि वशात् मनन जलधेः एव अंतः अंतरुदरम्। उदरस्य अंतः उदरस्य मध्ये निमग्नेन सर्वं निमग्नता भवति, अत्यंतम एकाग्रता। अन्यथा प्लवनं यदा भवति तो प्लवनं नाम मज्जनं नोच्यते। अतः मननरूप जलधेः एव उदरस्य अन्तः निमग्नेन प्रविष्टेन मया मनन जलधेः ए सरस ललित रस गंगाधर मणि यः उन्नीतः वर्तते, उद्धृतः वर्तते। तत्र निमज्जने क्लेशाः अनुभूताः। क्लेशैः निमग्नेन एतादृश मनन जलधौ प्रवेशे अनेके क्लेशाः दुःखानि अनुभूतानि।
अतः क्लेशेन इति नहीं क्लेशैः तन्नाना क्लेशैः सयत्नं विचारं विधाय एव यह ग्रंथः प्रणीयते तत्र प्रामाण्यं भवत्येव। अंतरुदरम् इति पदम् अत्र प्रयुक्तं तत्र विचारः भवति उदरस्य अन्तः अंतरुदरम् इति समासः कथं स्यात् यतो हि पारे मध्ये षष्ठ्या वा इत्यत्र पारे मध्ये इति शब्दद्वयमेव पठितम् अस्ति। अतः अन्तः शब्दः तत्र पठितः नास्ति। किन्तु अन्यत्र महाकवयः तथा प्रयोगं कुर्वन्ति। पारे मध्यम पारे गंगम यथा भवति तथैव अन्तः शब्दादपि अव्ययी भावः स्वीकरणीयः भवति। तथा विधा हि प्रयोगाः अनेकत्र दृश्यन्ते। एवं अन्तः उदरं मनन जलधेः उदरस्य अन्तः मध्यस्यापि मध्ये निमग्ने क्लेशैः निमग्नेन मया अस्मिन् लोके भूलोके आलंकारिक लोके उन्नीतः यः वर्तते उद्धृतः यः वर्तते ललित रसगंगाधर मणि स रचयतु। अयम पुनः किम कुर्वन् रचयतु तो हरन् विनाशयन्। किम विनाशयन् अंतर्ध्वान्तम्। अन्तः बुद्धौ यद्ध्वान्तं वर्तते अंतःकरणे अज्ञानम्। ध्वान्ते ध्वान्त शब्दस्य वाच्यः वर्तते अंधकारः। अंधकारे आवरकत्वं भवति। अज्ञानेपि आवरकत्वं वर्तते। अतः ध्वान्त शब्देन अत्र अज्ञानं अलंकार शास्त्र विषयम् अंतःकरण स्थितं यत् अज्ञानं वर्तते तत् हरन्। अयं रसगंगाधर ग्रंथः अलंकार शास्त्रीयम् अज्ञानं विपरीतं ज्ञानं वा हरन्नेव रचयतु। मणिः यः वर्तते सोपि हृदये धृतः। अन्तः यः अन्तर्गत ध्वान्तं वर्तते वस्त्रस्य धृतस्य वस्त्रस्य अन्तः यत् ध्वान्तं वर्तते तद्ध्वान्तम् अंधकारं हरत्येव। अंतर्ध्वान्त हरणकर्तृत्वं मणौ अपि वर्तते। पुनः कीदृशः तो हृदयम् अधिरूढः हृदये स्थितः। मणिः अपि हृदये स्थितः और अयं रसगंगाधरः हृदयं प्रविष्टः। यदि रसगंगाधरः हृदयम् अधिरूढः न भवति तर्हि ध्वान्तम् अज्ञानं न हरिष्यति। हृदयम् अंतःकरणं यदि प्रविष्टः भविष्यति तदैव ध्वान्तहरणम्। उपरिष्टात् केवल विचारे नाना दोषाः अत्र लभ्यन्ते।
यत्र नाना आलोचनाः टीकाकृद्भिः कृताः किन्तु पश्चात्तनैः टीकाकृद्भिः रसगंगाधर सिद्धान्तः एव समर्थितः तत्र तत्र कृताः आक्षेपाः निरस्ताः तो येषां टीकाकृतां हृदयम् अयम् अधिरूढः तेषाम् अंतर्ध्वान्तं हृतं तो हृदयम् अधिरूढः तत्रापि केषां तो गुणवतां न तु दोषदर्शिनां ये गुणवन्तः सन्ति गुणग्राहिणः हंसाः सन्ति तेषां हृदये अंतःकरणे प्रविष्टः मनिः अपि वक्षस्थलम् अधिरूढः तो एतादृशः यः रसगंगाधरः वर्तते स रचयतु किं रचयतु तो अलंकारान् सर्वान् अलंकार ग्रंथान् गलित गर्वान् रचयतु सर्वेषु अलंकार ग्रंथेषु गलित गर्वत्वं साधयतु यद्यपि अलंकार ग्रंथ कार्येषु गर्वः आसीत् यत् मदीयः अलंकार ग्रंथः अतीव उत्तमः किंतु अलंकार ग्रंथ कर्त्री गतः यः गर्वः वर्तते स गर्वः अलंकार ग्रंथेषु आरोपितः अतः अलंकार ग्रंथाः ये सन्ति ते ग्रंथाः एव गर्वरहिताः रच्यन्तां क्रियन्ताम् अनेन रसगंगाधर मणिना सर्वानपि अलंकार ग्रंथान् गलितः गर्वः समाप्तः गर्वः स्वोत्कर्षजन्यः यः गर्वः अहंकारः येषां तान् गलित गर्वान् करोतु रसगंगाधरे उदिते सति सर्वे अलंकार ग्रंथाः अलंकार ग्रंथकाराः गर्वरहिता भवन्तु येषाम् अहंकारः आसीत् यत् अस्माकम् एव ग्रंथः उत्तमः वर्तते इति एवं अलंकार ग्रंथेषु गलित गर्वत्वम् अत्र विधेयं भवति मणिः अपि यः वर्तते उदधेः आनीतः वर्तते तो यद्यपि रसगंगाधर मणिः इति मणि सामान्य बोधकः मणिशब्दः प्रयुक्तः किंतु उदधि संबंधेन यत्र कौस्तुभो मणिः ग्राह्यः तो यथा कौस्तुभो मणिः श्रेष्ठः भगवतः हृदयम् आरूढ़ः ध्वान्तं हरति तथैव ये भगवत सदृशाः भगवत भक्ताः गुणग्राहिणः ये सन्ति तेषां हृदयम् अधिरूढः अयं रसगंगाधरः सर्वोत्तमो भवतु इति आशंसनं करोति इति आशस्यते पंडित राजेन। अनेन पद्येन सूचितं यत् अत्र नाना क्लेशाः कृताः, अतः
अयम मणि कौस्तुभ मणि अस्ति। तो कौस्तुभ मणेः अपूर्वत्वं यथा वर्तते, यद्यपि नानामणयः समुद्रमथनात् प्रागपि पृथिव्यां स्युरेव, किन्तु कौस्तुभमणौ समुत्पन्ने अन्ये अलङ्काराः ये मण्यादयः आसन् ते निःश्रीकाः यथा जाताः तथा अस्मिन् रसगंगाधरे समुत्पन्ने सति उद्धृते सति अन्ये अलंकार ग्रंथाः निःश्रीकाः भवन्तु। अयं श्रेष्ठः कौस्तुभमणि सदृशः वर्तते। तो अयं ग्रंथः अपूर्वः अस्ति। अपूर्वत्वं प्रतिपादयितुम् अयं श्लोकः अभिहितः। तो निमग्नेन क्लेशैर्मनन जलधेरन्तरुदरं मयोन्नीतो लोके ललितरसगंगाधरमणिः हरन्नन्तर्ध्वान्तं हृदयमधिरूढो गुणवताम् अलंकारान् सर्वानपि गलितगर्वान् रचयतु। इत्थम् अद्य पद्यत्रयं विचारितम्।